श्रीचन्द्रकवचम्। अस्य श्री चन्द्रकवच स्तोत्र महामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं संशक्तिः ॐ कीलकं सोमग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। सोमं द्विभुज पद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं। सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः। घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः। सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः। उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः। कटिं सुधाकरः पातु उरः पातु ससन्धरः। मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः। पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः। एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुज पद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं। सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः। घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः। सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः। उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः। कटिं सुधाकरः पातु उरः पातु ससन्धरः। मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः। पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः। एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुज पद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं। सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः। घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः। सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः। उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः। कटिं सुधाकरः पातु उरः पातु ससन्धरः। मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः। पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः। एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुज पद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं। सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः।
घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं
शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकम् यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकम् यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकम् यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूर्मुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षिकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकम् यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च
शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत् सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु
जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः
सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं चन्द्रस्य कवचं मुदा शशि पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करोतु मे पातु स्कन्दो पातु सुधात्मकः उरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु उरः पातु ससन्धरः मृगाङ्को जानुनी पातु जङ्गे पावत्मृताब्धिजः पादो हिमकरः पातु पातु चन्द्रोऽखिलं वपुः एतद्धिकवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठे शृणुयाद्यापि सर्वत्र विजयी भवेत्। इति श्री ब्रह्मवैवर्त महापुराणे दक्षिणखण्डे श्रीचन्द्रकवचं सम्पूर्णम्।